ईशानाम् जयतोऽस्य वेङ्कटपतेर्विष्णोः पराम् प्रेयसीम् तद्वक्षस्थलनित्यवासरसिगाम् तत्क्षान्तिसंवर्धिनीम् पद्मालङ्कृतपाणिपल्लवयुगाम् पद्मासनस्थाम् प्रियम् वात्सल्यादिगुणोज्ज्वलाम् भगवतीम् वन्दे जगन्मातरम् ईशानाम् जगतोऽस्य वेङ्कटपतेर्विष्णोः पराम् प्रेयसीम् तद्वक्षस्थलमित्यवासरसिकाम् दक्षान्ति सम्बद्धिनीम् पद्मालङ्कृतपाणिपल्लवयुगाम् पद्मासनस्थाम् श्रियम् वात्सल्यादिगुणोज्ज्वलाम् भगवतीम् वन्दे जगन्मारम् श्रीमन्कृपाजलनिधे कृत सर्वलोक सर्वज्ञशक्तनदवत्सल सर्वशेषिम् स्वामिन् सुशीलसुलभाश्रितपारिजात श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये आ नूपुरार्पितसुजात सुगन्धिपुष्पसौरभ्यसौरभकरौ समसन्निवेशौ सौम्यौ सदानुभवनेऽपि नवानुभाव्यौ श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये सद्योऽभिकासि समुदित्वरसान्द्ररागसौरभ्यनिर्भरसरोरुह सम्यक्षु साहसपदेषु विलेखयन्तौ श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये रेखामयध्वजसुधाकलशतपत्रभज्राङ्कुशाम्बूहकल्पकशङ्खचक्रैः भव्यैरलङ्कृततलौ परतत्वचिह्नैः श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये ताम्रोदरद्युतिपराजितपद्मरागौ बाह्यैर्महोभिरभिभूत महेन्द्रनीलौ उद्यन्नखांशुभिरुलस्तशशाङ्कभासौ श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये स प्रेमभीतिकमलकलपल्लवाभ्याम् सम्वाहनेऽपि सपदि क्लमवादधानौ कान्ता भवाङ्मनसगोचरसौकुमार्यौ श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये लक्ष्मीमहीतदनुरूपे आन्ध्रमालाधरम् शङ्खम् चक्रायुधारिणम् श्रीनरसिंहम् महावीरम् नमामीर्णौ चर्यमेतदभिवीक्षितु काम एषः राज्ञा सहैव निरगत् प्रथित प्रभावः क्षेत्रम् च कूटवति श्रीनारसिंह जगतः कुरु सुप्रभा प्युपात्तौ भूयस्तथेति तवपानितल प्रदिष्ठौ श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये पार्थाय तत्सदृशसारथिना त्वयैव यौ दर्शितौ स्वचरणौ शरणम् व्रजेति। भूयोऽपि मह्यमिहतौ करदर्शितौ ते श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये शिरसि श्रीवेङ्कटाद्रिशिखरेशिरसिश्रुतीनाम् चित्तेऽप्यनन्यमनसाम् सममाहितौ ते श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये हम्ना न हृष्यदवनीतलकीर्णपुष्पौ श्रीवेङ्कटा